संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने ऋकारांत शब्दों के बारे में जानकारी प्राप्त की है। इस पाठ में द्वितीय विभक्ति के बारे में थोड़ी जानकारी प्राप्त करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। वयं ऋकारान्त शब्दानां एकवचन बहुवचन रूपाणि वयं पठितवन्तः। इदानीं वयं विभक्ति विषये किञ्चित् पठामः। संस्कृते 7 विभक्तयः सन्ति। संस्कृते कति विभक्तयः सन्ति? काः ताः? अहं वदामि। प्रथमा विभक्तिः, द्वितीया विभक्तिः, तृतीया विभक्तिः, चतुर्थी विभक्तिः, पंचमी विभक्तिः, षष्ठी विभक्तिः, सप्तमी विभक्तिः एवं 7 विभक्तयः सन्ति। एकवारं वदन्तु। प्रथमा विभक्तिः, द्वितीया विभक्तिः, तृतीया विभक्तिः, चतुर्थी विभक्तिः, पंचमी विभक्तिः, षष्ठी विभक्तिः, सप्तमी विभक्तिः। पूर्वतन पाठे वयं प्रथमा विभक्तेः रूपाणि ज्ञातवन्तः। इदानीं पुनस्मरणं कुर्मः। अहम् एकवचनवाक्यानि वदामि, भवन्तः बहुवचनवाक्यानि वदन्तु। यथा बालकः गच्छति, बालकाः गच्छन्ति। कविः लिखति, कवयः लिखन्ति। गुरुः पाठयति, गुरवः पाठयन्ति। माता पाकं करोति, मातरः पाकं कुर्वन्ति। पिता धनं सम्पादयति, पितरः धनं सम्पादयन्ति। एतादृशवाक्यानि भवन्तः वदन्ति वा? एकैकवाक्यं वदन्तु। पिता धनं सम्पादयति, पितरः धनं सम्पादयन्ति। उत्तमम्। उपविशतु। अहम् एकवचनवाक्यानि वदामि, भवन्तः बहुवचनवाक्यानि वदन्तु। बालकः गृहम् आगच्छति, माता पाकं करोति, भ्राता आगच्छति, कार्यकर्ता कार्यं करोति। नद्यः प्रवहन्ते, मातरः अन्नं परिवेशयन्ते, गुरवः पाठं पाठयन्ति। गिरयः उन्नताः सन्ति, शत्रवः युद्धं कुर्वन्ति, नर्तक्यः नृत्यं कुर्वन्ति, नर्तक्यः नृत्यं कुर्वन्ति, नर्तक्यः नृत्यं कुर्वन्ति। विद्यालये वक्तारः सन्ति। उत्तमम्। लेखन्यः न सन्ति। पिताः उद्योगं कुर्वन्ति। उत्तमम्। भ्रातरः क्रीडाङ्गणे क्रीडन्ति। यतयः वने सन्ति। उत्तमम्। रक्षितारः रक्षन्ति, कर्मकरः शुचिं कुर्वन्ति। कर्मकर्यः स्वच्छं कुर्वन्ति। पुनः वदतु। कर्मकरः स्वच्छं कुर्वन्ति। नार्यः कुत्र गच्छन्ति? उत्तमम्। कवयः चिन्तयन्ति, कूप्यः भग्नाः सन्ति, द्रोण्यः अत्र सन्ति। अद्य 5 अवधयः सन्ति, पाठे 5 सन्तयः सन्ति, पाठे उत्तमनीतयः सन्ति। वयम् इदानीं प्रथमा विभक्तिरूपाणि सम्यक् ज्ञातवन्तः। इदानीं द्वितीया विभक्तिरूपाणि पश्यामः। ग्रन्थः अस्ति, अहं ग्रन्थं स्वीकरोमि। बालकः विद्यालयं गच्छति, बालकः पाठं पठति, देवालयं गच्छति। एतादृशानि वाक्यानि वयं पूर्वमेव पठितवन्तः। इदानीम् एकैकं वाक्यं वदन्ति वा? भवान् वदतु। अहं विद्यालयं गच्छामि। उत्तमम्। बालकः स्यूतम् आनयति, अहं बालकं ताडयामि। अहं सुधाखण्डं स्वीकरोमि। उत्तमम्।
सैनिकः देशं रक्षति। उत्तमम्। अहं शिक्षकं पश्यामि। अहं घटं भञ्जयामि। अहं कौशलं पश्यामि। कपिः वृक्षम् आरोहति। अहं चषकम् आनयामि। वयं शिक्षकं पश्यामः। सः बालकं पाठयति। अहं हस्तं प्रदर्शयामि। अहं हस्तं प्रदर्शयामि। पुनः वदतु। अहं हस्तं प्रदर्शयामि। माता आसन्दम् आनयति। बालकः शिक्षकं नमति। बालिका दीपं ज्वालयति। उत्तमम्। गोपी कृष्णम् आश्रयति। समीचीनम्। रामः रमेशं पश्यति। अहं रामं वदामि। बालिका दण्डं स्वीकरोति। उत्तमम्। द्वितीया विभक्तेः एकवचनरूपाणि वयं जानीमः एव। इदानीं बहुवचनरूपाणि पठामः। चमसं प्रदर्शयामि। चमसान् प्रदर्शयामि। चमसं प्रदर्शयामि। चमसान् प्रदर्शयामि। चषकं स्वीकरोमि। चषकं स्वीकरोमि। चषकान् स्वीकरोमि। चषकान् स्वीकरोमि। चाकलेहं ददामि। चाकलेहं ददामि। चाकलेहान् ददामि। चाकलेहान् ददामि। चषकं चषकान्। चषकम् एकवचने, चषकान् बहुवचने। चमसम् एकवचने, चमसान् बहुवचने। चमसान्, चषकान्, चाकलेहान्। भवान् दन्तान् प्रदर्शयतु। उत्तमम्। सर्वे हस्तान् उत्तोलयन्तु। स्वस्थाने स्थापयन्तु। अहं द्वितीयाविभक्तेः एकवचनरूपाणि वदामि। भवन्तः बहुवचनरूपाणि वदन्तु। वेदं, वेदान् एवं बहुवचनरूपाणि वदन्तु। यथा ग्रन्थं, ग्रन्थान्। देवं, चालकं, छात्रं, भक्तं, चषकं, वैद्यं, कूर्चं, दीपं, शिक्षकं, विद्यालयं, दर्पणं, मृगं, पुरुषं, समुद्रं, कोशं। अहम् इदानीं वाक्यानि वदामि। तत्र द्वितीया विभक्ति एकवचनरूपाणि भवन्ति। भवन्तः परिवर्तनं कृत्वा द्वितीया विभक्ति बहुवचनरूपाणि उपयुज्य वाक्यानि वदन्तु। यथा बालकः पाठं पठति। बालकः पाठान् पठति। एवं वदन्ति वा? अहं पाठं पठामि। बालकः ग्रन्थं नयति। पंडितः वेदं पठति। शिक्षकः विद्यालयं गच्छति। अर्चकः देवालयं गच्छति। भवान् चषकम् आनयतु। पुरुषः श्लोकं वदति। यह आप जानते ही हैं कि आकारांत पुल्लिंग शब्दों का द्वितीय विभक्ति एक वचन रूप पाठम, ग्रंथम, छात्रम इस प्रकार हैं। उनका बहुवचन रूप पाठान, ग्रंथान, छात्रान इस तरह होते हैं। वयम् इदानीं द्वितीया विभक्तेः एकवचन बहुवचन रूपाणि ज्ञातवन्तः। द्विवचन रूपाणि एवं भवन्ति। अहं हस्तौ
उत्तोलयामि, अहम हस्तौ उत्तोलयामि, अहम ग्रंथौ स्वीकरोमि, अहम ग्रंथौ स्वीकरोमि, अहम चषकौ ददामि, अहम चषकौ ददामि, अहम चषकौ ददामि, ग्रंथः ग्रंथौ, चषकः चषकौ, बालकः बालकौ, दन्तः दन्तौ, कंठः कंठौ, विद्यालयः विद्यालयः, अध्यापकः पादः कर्णः केशः हस्तः ग्रंथः। अहम द्वितीया विभक्ति एकवचने रूपाणि वदामि, भवन्तः द्वितीया विभक्ति द्विवचने रूपाणि वदन्तु। यथा बालकं बालकौ, चषकं चषकौ, चषकं कर्णं पादं हस्तं मार्गं समुद्रं आकाशं कोशं। इदानीं वयम् आकारान्त शब्दानां द्वितीया विभक्ति रूपाणि जानीमः। पत्रिका अस्ति, पत्रिकां स्वीकरोमि, पत्रिकां स्वीकरोमि। पत्रिकाः सन्ति, पत्रिकाः सन्ति, पत्रिकाः स्वीकरोमि, पत्रिकाः स्वीकरोमि, पत्रिकां स्वीकरोमि, पत्रिकाः स्वीकरोमि। सञ्चिकां स्वीकरोमि, सञ्चिकां स्वीकरोमि, सञ्चिकाः सञ्चिकाः स्वीकरोमि, सञ्चिकाः ददामि, सञ्चिकाः ददामि। मापिकाः मापिकाः ददामि, मापिकाः ददामि। सञ्चिका सञ्चिकाः, सञ्चिकां स्वीकरोमि, सञ्चिकाः स्वीकरोमि। मापिका मापिकाः, मापिकां ददामि, मापिकाः ददामि। अहम् इदानीं शब्दान् वदामि, भवन्तः द्वितीया विभक्ति एकवचनरूपाणि वदन्तु, भवत्यः बहुवचनरूपाणि वदन्तु। यथा पत्रिका पत्रिकां पत्रिकाः, पत्रिका छात्रा शाटिका कुंचिका शिक्षिका वैद्या पेटिका अवकरिका माला शाला मापिका संचिका महिला सेविका नासिका बालिका आकारांत स्त्रीलिंग शब्दों का बहुवचन रूप पत्रिकाः, लताः, मालाः इस प्रकार होते हैं। इनका प्रथमा विभक्ति और द्वितीय विभक्ति के बहुवचन रूप तो समान ही होते हैं। जैसे प्रथमा विभक्ति में पत्रिकाः, द्वितीय विभक्ति में पत्रिकाः, प्रथमा विभक्ति में मालाः, द्वितीय विभक्ति में मालाः,
देवकी यशोदानन्दगोपं च भूयो भूयो नमाम्यहम् कृष्णं च बलभद्रं च वसुदेवं च देवकी यशोदानन्दगोपं च भूयो भूयो नमाम्यहम् कृष्णं च बलभद्रं च वसुदेवं च देवकी यशोदानन्दगोपं च भूयो भूयो नमाम्यहम् कृष्णं च बलभद्रं च वसुदेवं च देवकी यशोदानन्दगोपं च भूयो भूयो नमाम्यहम्। इदानीं वयम् एकं सुभाषितं शृणुमः। न कश्चिदपि जानाति किं कस्य श्यो भविष्यति अतः श्वः करणीयानि कुर्यात् अद्यैव बुद्धिमान् कुर्यात् अद्यैव बुद्धिमान्। न कश्चिदपि जानाति न कश्चिदपि जानाति किं कस्य श्वो भविष्यति अतः श्वः करणीयानि कुर्यात् अद्यैव बुद्धिमान् कुर्यात् अद्यैव बुद्धिमान्। सुभाषितस्य अर्थः एवम् अस्ति। भविष्यविषये कोऽपि न जानाति। पंडिताः अपि श्वः किं भविष्यति परश्वः किं भविष्यति इति वक्तुं न शक्नुवन्ति। एवं तर्हि सामान्याः भविष्यतः विषये कथं ज्ञातुं शक्नुवन्ति? तेन कारणेन श्वः करणीयानि कार्याणि उत्तमानि कार्याणि शीघ्रं शीघ्रं वयं कुर्मः। श्वः करोमि परश्वः करोमि अनन्तरं करोमि एवं उक्त्वा अग्रे अग्रे नयामः चेत् उत्तमानि कार्याणि कर्तुं वयं न शक्नुमः। तेन कारणेन बुद्धिमन्तः जनाः उत्तमानि समीचीनानि कार्याणि श्वः करणीयानि कार्याणि अपि अद्यैव कुर्वन्ति। कदा कस्य किं भविष्यति इति केऽपि न जानन्ति। अतः बुद्धिमान् श्वः करणीयानि कार्याणि अद्यैव कुर्यात्। सुभाषित का अर्थ यह है कि कल क्या होने वाला है यह कोई नहीं जानता। कल हम रहेंगे या नहीं यह भी निश्चित नहीं है। इस स्थिति में हमें किसी भी काम को कल के लिए नहीं छोड़ना चाहिए। जो काम कल करना है उसे आज ही कर लेना चाहिए। यही बुद्धिमान मनुष्यों का लक्षण है। सुभाषितस्य अर्थः एवम् अस्ति। भविष्यविषये कोऽपि न जानाति। पंडिताः अपि श्वः किं भविष्यति परश्वः किं भविष्यति इति वक्तुं न शक्नुवन्ति। एवं तर्हि सामान्याः भविष्यतः विषये कथं ज्ञातुं शक्नुवन्ति? तेन कारणेन श्वः करणीयानि कार्याणि उत्तमानि कार्याणि शीघ्रं शीघ्रं वयं कुर्मः। श्वः करणीयानि कार्याणि
इदानीम् एकां कथां वदामि। बर्हानपुरे केशवशास्त्री नाम कश्चन जनः आसीत्। सः नितरां दरिद्रः आसीत्। एकस्मिन् दिने सः शिवमन्दिरं गत्वा एवं प्रार्थनां कृतवान्। अहं भवतः समीपे ऐश्वर्यस्य याचनां न कृतवान्। मम पुत्रस्य रोगः अस्ति। तस्य चिकित्सार्थं कृपया धनं ददातु इत्येव अहं प्रार्थनां कृतवान्। धनमपि भवान् एतावत् पर्यन्तं न दत्तवान्। सः एवं ईश्वरस्य उपरि निन्दावचनानि वदन् आसीत्। किञ्चित् समयः गतः। सर्वत्र मौनम् आसीत्। बहिः कश्चन कोलाहलः श्रुतः। केशवशास्त्री तत्र गत्वा तेषां सम्भाषणं श्रुतवान्। तदा सः ज्ञातवान् ते सैनिकाः शिवाजी च आसन्। तेषु एकः सैनिकः शिवाजेः समीपं गत्वा उक्तवान्, वयम् अद्य रात्रौ अत्रैव तिष्ठामः। भवान् इदानीमेव ज्वरपीडितः अस्ति। रात्रौ वयं यात्रां कर्तुं न शक्नुमः। ते सर्वे तत्रैव तिष्ठामः इति निश्चयं कृतवन्तः। केशवशास्त्री एतेषां सम्भाषणं श्रुतवान्। केशवशास्त्री ज्ञातवान् यत् एषः शिवाजी, अन्ये तस्य अनुचराः इति। सः पूर्वस्मिन् दिने एव एकां वार्तां श्रुतवान् आसीत्। शिवाजी तस्य सैनिकैः सह आग्रा नगरतः पलायनं कृतवान् इति। यवनराजः घोषितवान् अस्ति यत् शिवाजी कुत्र अस्ति इति यः वदति तस्मै पारितोषिकं ददामि इति। केशवशास्त्री चिन्तयति यत् शिवाजी कुत्र अस्ति इति अहं वदामि चेत् अहं पारितोषिकं प्राप्नोमि। सः शीघ्रं गृहं गच्छति। गृहजनैः सह विचारं करोति। अनन्तरं यवनराजस्य समीपं वक्तुं गच्छति। तदा तस्य गृहे तस्य स्नुषा एतां वार्तां श्रुतवती आसीत्। सा चिन्तयति, सः इदानीं यवनानां समीपं वदति चेत् मम पत्युः जीवनस्य रक्षणं भवेत्, किन्तु शिवाजेः जीवस्य अपायः भवेत्। सा शीघ्रं रात्रौ मन्दिरं प्रति गच्छति। तत्र गत्वा शिवाजेः समीपं सा वदति, मम श्वशुरः इदानीं भवान् अत्र अस्ति इति यवनानां समीपं वक्तुं गतवान् अस्ति। भवान् इदानीमेव इतः रक्षां प्राप्नोतु। शिवाजी अनुक्षणमेव ततः गतवान्। केशवशास्त्री किञ्चित् समयानन्तरं सैनिकैः सह तत्र आगतवान्, किन्तु तत्र केऽपि न आसन्। केशवशास्त्री दुःखेन मन्दिरस्य अन्तः प्रविष्टवान्। सः तत्र एक सुवर्णपात्रं दृष्टवान्। तत्र 100 सुवर्णनाणकानि आसन्। केशवशास्त्री ज्ञातवान् एतानि नाणकानि मम पुत्रस्य चिकित्सानिमित्तं शिवाजी स्थापितवान् इति। सः नाणकानि स्वीकृतवान्। तत्र सः सन्तुष्टः। सः स्वस्य चिन्तनविषये नितरां लज्जाम् अनुभूतवान्। शिवाजेः औदार्यविषये पुनः पुनः चिन्तितवान्। धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।